श्रीवेङ्कटेशं लक्ष्मीशम् अनिष्टज्ञम् अभीष्टदं चतुर्मुखेरतनयं श्रीनिवासं भजे अनिशम्। श्रीवेङ्कटेशो वासुदेव प्रद्युम्नोमितविक्रमा सङ्कर्षणो निरुद्धश्च शेषाद्रिपतिरेव च जनार्दनपद्मनाभो वेङ्कटाचलवासक सृष्टिकर्ता जगन्नाथो माधवो भक्तवत्सल गोविन्दो गोपति कृष्ण केशवो गरुडध्वज वराहो वामनश्चैव नारायण अधोक्षज श्रीधरः पुण्डरीकाक्षं सर्वदेवस्थितो हरिः श्रीनरसिंहो महासिंह सूत्रकार पुरातन रमानाथो महीभर्ता भूधरः पुरुषोत्तमः शोलपुत्रप्रियशान्तो ब्रह्मादीनां वरप्रद श्रीनिधिः सर्वभूतानां भयकृद्भयनाशक श्रीरामो रामभद्रश्च भवबन्धैकमोचक भूतावासो गृहवास श्रीनिवास श्रियपतिः अच्युतानन्तगोविन्दो विष्णोर्वेङ्कटनायक सर्वदेवैकशरणं सर्वदेवैकदैवतं समस्तदेवकवचं सर्वदेवशिखामणि इतीदं कीर्तनीयस्य विष्णोरमिततेजस त्रिकालेयः पठे नित्यं पापतस्य न विद्यते राजद्वारे पठेद्घोरे सङ्ग्रामे रिपुसङ्कटे भूतसर्पपिशाचादि भयं नास्ति कदाचन अपुत्रो लभते पुत्रान् निर्धनो धनवान् भवेत् रोगार्ते मुच्यते रोगात् बद्धो मुच्येत बन्धनात् यद्यदिष्टतमं लोके ततः प्राप्नोत्यसंशयम् ऐश्वर्यं राजसन्मानं मुक्तिफलप्रदं विष्णोर्लोकैकसोपानां सर्वदुःखविनाशनं सर्वैश्वर्यप्रदं ऋणां सर्वमङ्गलकारकं मायावी परमानन्दं त्यक्त्वा वैकुण्ठमुत्तमं स्वामी पुष्करिणीतीरे रमया सह मोदते कल्याणाद्भुतगात्राय कामितार्थाय प्रदायिने श्रीमद्वेङ्कटनाथाय श्रीनिवासाय मङ्गलम्। इति श्रीब्रह्माण्डपुराणे ब्रह्मनारदसंवादे वेङ्कटगिरिमहात्म्ये श्रीवेङ्कटेश्वरस्तोत्रं सम्पूर्णम्। श्रीकृष्णार्पणमस्तु।